दशकं 22, 8, 9, 10, 11 अनेन भोजन्म सहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृतिः कृता यदग्रहीन्नाम भयाकुलो हरेः हरेः रे पक्कदल्लि विसर्ग बंदिरोद्रिंद हरेः इति प्रभो त्वत्पुरुषा बभाषिरे अनेन भोजन्म सहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृतिः कृता यदग्रहीन्नाम भयाकुलो हरेः इति प्रभो त्वत्पुरुषा बभाषिरे नृणाम बुद्ध्यापि मुकुन्द कीर्तनं दहत्य घौघान् महिमास्य तादृशः यथाग्नि रेधांसि यथौषधं गदा नितिप्रभो त्वत्पुरुषा बभाषिरे नृणाम बुद्ध्यापि मुकुन्दकीर्तनं दहत्य घौघान् महिमास्य तादृशः यथाग्निरेधांसि यथौषधं गदा नितिप्रभो त्वत्पुरुषा बभाषिरे इति ऋत्येर्याम्य भटैरपाश्रुते भवद्भटानां च गणे तिरोहिते भवत्स्मृतिं स्थागे सावत्तु मावत्तु ऋकार भवत्स्मृतिं कंचन कालमाचरन् भवत्पदं प्रापि भवद्भटैरसौ इति ऋत्येर्याम्य भटैरपाश्रुते भवद्भटानां च गणे तिरोहिते भवत्स्मृतिं कंचन कालमाचरन् भवत्पदं प्रापि भवद्भटैरसौ स्वकिङ्करावेदन शङ्कितो यमः त्वदङ्घ्रि भक्तेषु न गम्यतामिति स्वकीय भृत्यान सिशिक्ष दुच्छकैः सदेव वातालयनाथ पाहि माम् स्वकिङ्करावेदन शङ्कितो यमः त्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्यान सिशिक्ष दुच्छकैः सदेव वातालयनाथ पाहि माम् अनेन भोजन्म सहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृतिः कृता यदग्रहीन्नाम भयाकुलो हरेः इति प्रभो त्वत्पुरुषा बभाषिरे नृणाम बुद्ध्यापि मुकुन्दकीर्तनं दहत्य घौघान् महिमास्य तादृशः यथाग्निरेधांसि यथौषधं गदा नितिप्रभो त्वत्पुरुषा बभाषिरे इति ऋत्येर्याम्य भटैरपाश्रुते भवद्भटानां च गणे तिरोहिते भवत्स्मृतिं कंचन कालमाचरन् भवत्पदं प्रापि भवद्भटैरसौ स्वकिङ्करावेदन शङ्कितो यमः त्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्यान सिशिक्ष दुच्छकैः सदेव वातालयनाथ पाहि माम्।